इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। राजस्थाने त्रयोविंशत्यधिक-द्विसहस्रतमवर्षस्य आरक्षिमहानिदेशकानाम् आरक्षिमहानिरीक्षकाणां च अखिलभारतीयसम्मेलनम् अद्य जयपुरनगरे सम्पन्नम्। केन्द्रीय महिला बालविकास मन्त्री अथ अल्पसंख्यककार्यमन्त्री च स्मृति ईरानी द्विदिवसीययात्रायाम् अद्य सऊदी अरबराष्ट्रं सम्प्राप्ता। नागरिकोड्डयन महानिदेशालयेन अमेरिकायां विमानस्य आपत्कालिकावतरणस्य घटनानन्तरं स्वदेशिकविमानेभ्यः सर्वेषां बोयिंग 7378 मैक्स इत्याख्यानां विमानानाम् आपत्कालिकनिर्गमनद्वाराणां शीघ्रनिरीक्षणस्य निर्देशः प्रख्यापितः। बांग्लादेशे सामान्यनिर्वाचनाय अद्य शान्तिपूर्णं मतदानं सञ्जातम्। अपि च महिलानां क्रिकेट स्पर्धायाम् अद्य भारत ऑस्ट्रेलिया दलयोः मध्ये 20-20 क्रिकेट शृङ्खलायाः द्वितीया स्पर्धा क्रीडिष्यते। अथ वार्ताः विस्तरेण। राजस्थानराज्ये त्रयोविंशत्यधिक-द्विसहस्रतमवर्षस्य आरक्षिमहानिदेशकानाम् आरक्षिमहानिरीक्षकाणां च अखिलभारतीयसम्मेलनं जयपुरनगरे सम्पन्नम्। त्रिदिवसात्मकं सम्मेलनमिदं जयपुरनगरस्य राजस्थान अन्ताराष्ट्रियकेन्द्रे समनुष्ठितम्। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी, गृहमन्त्री अमित शाह च सम्मेलनस्य अस्य समापन समारोहे सर्वेषु महत्वपूर्णसत्रेषु भागम् अभजताम्। राष्ट्रिय सुरक्षा परामर्शदेन सह अनेके वरिष्ठाधिकारिणश्चापि अस्मिन् सम्मेलने उपस्थिताः आसन्। सम्मेलनेऽस्मिन् साङ्गणिकापराधनियन्त्रणम्, आरक्षिसेवासु प्रौद्योगिक्याः उपयोगः इत्यादयाः विषयाः चर्चिताः। केन्द्रीय महिला बालविकास मन्त्री अथ अल्पसंख्यककार्यमन्त्री च स्मृति ईरानी द्विदिवसीययात्रायाम् अद्य सऊदी अरबराष्ट्रं सम्प्राप्ता। विदेश संसदीय कार्यमन्त्री वी मुरलीधरनः अपि तया सह विद्यते। श्रीमती ईरानी जद्दाह स्थले द्विपक्षीय हज सन्धौ हस्ताक्षराणि विधातुं प्रस्थितस्य शिष्टमण्डलस्य नेतृत्वं विदधाति। श्रीमती ईरानी सऊदी अरब देशस्य हज उमराह मन्त्रिणा डॉक्टर तौफीक बिन फौजान अल रबियाह इत्यनेन सह द्विपक्षीयोपवेशनम् अपि करिष्यति। अत्रावसरे परस्परहितविषयेषु अथ अस्मिन् वर्षे आयोक्ष्यमाण हज सम्बद्ध विषयेषु विचारविमर्शो भविष्यति। शिष्टमण्डलं तत्र भारतीय व्यापार समुदायेन भारतवासिभिश्च साकं मेलिष्यति। श्रीमती ईरानी स्वः सऊदी अरब हज उमराह मन्त्रालयद्वारा जदाह क्षेत्रे आयोज्यमाणस्य तृतीय हज उमराह सम्मेलनस्य उद्घाटन समारोहे अपि उपस्थास्यति। श्रीमती ईरानी वर्यायाः एषा यात्रा देशद्वयस्य समेधमानानां सुदृढ राजनैतिक सम्बन्धानाम् अथ समेधमान परस्पर सहयोगस्य च प्रतीकरूपा वर्तते। नागरिकोड्डयन महानिदेशालयेन अमेरिकायां विमानस्य आपत्कालिकावतरणस्य घटनानन्तरं स्वदेशी विमानसमवायेभ्यः सर्वेषां बोयिंग 7378 मैक्स इत्याख्यानां विमानानाम् आपत्कालिक निर्गमनद्वाराणां शीघ्रनिरीक्षणस्य निर्देशः प्रख्यापितः। महानिदेशालयेन अलास्का एयरलाइन्स इति नामधेयकस्य विमानस्य बोयिंग 737 मैक्स 9 इत्येतस्य घटनां निध्याय अयं दिङ्निर्देशः प्रसारितः। अवधेयं वर्तते यत् गत शुक्रवासरे अलास्का इति समवायस्य विमानस्य वातायनं समेत्य बाह्यभागः उड्डयनसमये वायौ पतितः, येन कारणेन आपत्कालिकरूपेण संयुक्तराष्ट्रस्य पोर्टलैंड इत्यत्र जातम्। सम्प्रति एयर इंडिया एक्सप्रेस स्पाइसजेट आकाशा विमानसेवानां समूहे 7378 इति मैक्स विमानानि सम्मिलितानि सन्ति।
प्रधानमन्त्री नरेन्द्र मोदी श्वः गुजरातस्य त्रिदिवसीयां यात्रां प्रति यास्यति। ततः परं प्रधानमन्त्री मंगलवासरे गांधीनगरस्य महात्मा मन्दिरे विश्वनेतृभिः साकं द्विपक्षीकीं वार्तां विधास्यति। सहैव शीर्ष वैश्विक निगमानां मुख्य कार्यकारी अधिकारिभिः समम् उपवेशनमपि करिष्यति। तस्मिन्नेव दिवसे असौ वाइब्रेंट गुजरात ग्लोबल ट्रेड शो इत्यस्यापि उद्घाटनं करिष्यति। तदनन्तरं बुधवासरे प्रधानमन्त्री वाइब्रेंट गुजरात वैश्विक सम्मेलनस्य 24-अधिक-2000 उद्घाटनं करिष्यति। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारतीय ऋतुविज्ञान विभागेन प्रोक्तं यत् अद्य प्रभाते पंजाब हरियाणा चण्डीगढ़ राज्यानां केचन भागेषु कुज्झटिका प्रभावः दृष्टः। ऋतुविभागेन प्रोक्तं यत् एतेषु क्षेत्रेषु न्यूनतमं तापमानं 6-9 डिग्री सेल्सियस् मितम् अभवत्। ऋतुविभागस्य पूर्वानुमानानुसारेण आगामि दिनद्वयं यावत् पश्चिमोत्तर भारते घनधूमिका दृश्यते। पाकिस्तानाधिकृते जम्मू कश्मीरे आर्थिक साहाय्यस्य प्रत्यावर्तनम् अथ मूल्यवृद्धिं च आलक्ष्य विरोध प्रदर्शनम् अद्य एकादशे दिने अपि अनुवर्तते। विरोध प्रदर्शनानां नेतृत्वकर्तॄणां संघटनानाम् अध्यर्थना अस्ति यत् प्रशासनं यावत् गोधूमस्य मूल्येषु अपचितिं नैव करिष्यति तावत् प्रदर्शनानि भविष्यन्ति। मूल्यवृद्धि कारणेन जनमनस्सु असन्तोषः दृश्यते। अवधेयम् अस्ति यत् प्रतिदिनं प्रदर्शनकारिणां संख्या समेधमाना वर्तते। रक्षामन्त्री राजनाथ सिंहः श्वः द्विदिवसीय यात्रार्थं ब्रिटेन राष्ट्रं यास्यति। अस्मिन् अवधौ रक्षामन्त्री ब्रिटेन रक्षामन्त्रिणा ग्रांड सेप्पस् इत्यमुना सह द्विपक्षीय वार्तां करिष्यति। रक्षामन्त्रालयेन उक्तं यत् द्वयोः मन्त्रिणोः मध्ये रक्षा सुरक्षा अथ औद्योगिक सहयोगानां विषये व्यापकचर्चायाः आशा विद्यते। श्री सिंहः तत्रत्येन प्रधानमन्त्रिणा ऋषि सुनकेन विदेशमन्त्रिणा डेविड कैमरून इत्यनेन च समं विचारविमर्शम् अपि करिष्यतीति सम्भाव्यते। चेन्नईनगरे अद्यारभ्य दिनद्वयात्मकस्य वैश्विक निवेशक सम्मेलनस्य प्रारम्भो भवति। केन्द्रीय वाणिज्योद्योग मन्त्री पीयूष गोयलः सम्मेलनम् एतत् उद्घाटयिष्यति। एतस्मिन् उपवेशने जर्मनी, डेनमार्क, सिंगापुर, दक्षिण कोरिया, जापान, फ्रांस, ऑस्ट्रेलिया, ब्रिटेन देशाः सहभागिनो भविष्यन्ति। वाणिज्यमन्त्री श्री गोयलः चेन्नई नगरे अनेकेषु स्थानेषु विकसित भारत संकल्प यात्रायां भागं भजिष्यति। राजधान्यां नवदिल्ल्यां शीतप्रकोपं निध्याय प्राथमिक पाठशालासु पंचमीं कक्षां यावत् शीतावकाशः समेधितः। अधुना प्राथमिक कक्षाभ्यः शुक्रवासरं यावत् अवकाशो भविष्यति। सामाजिक संचार माध्यमेन दिल्ल्याः शिक्षामन्त्री आतिशी एतत् विवरणं प्रस्तुतवती। बांग्लादेशे संसत् सदस्यानां निर्वाचनाय अद्य शान्तिपूर्णं मतदानं सञ्जातम्। तत्र 28 राजनैतिकदलानां 1,70,900 प्रत्याशिनः निर्वाचने विद्यन्ते। बांग्लादेशे सामान्य निर्वाचनेषु मतदानाय 42,000 मतदानकेन्द्राणि स्थापितानि। इस्राएल देशीयेन रक्षाबलेन प्रोदीरितं यत् अनेन उत्तरी गाजा पट्टिकायां हमास इत्येतस्य नियोजितसंरचनायाः विनष्टकार्यं सम्पूरितम्। सेनायाः प्रवक्ता डेनियल हगारी इत्येषः वार्ताहरन् संसूचितवान् यत् अधुना अस्मिन् क्षेत्रे केचन फलिस्तीन आतंकवादिनः कार्यरताः सन्ति। असौ प्रावोचत् यत् इस्राएल देशेन उत्तरगाजा पट्टिकायां 8,000 आतंकवादिनः मारिताः। इस्राएल देशः सम्प्रति दक्षिणमध्य गाजा क्षेत्रयोः हमासेन स्थापितेषु केन्द्रेषु ध्यानं प्रददाति। महिलानां क्रिकेट स्पर्धायाम् अद्य
भारत ऑस्ट्रेलिया दलयोः मध्ये 20-20 क्रिकेट श्रृङ्खलायाः द्वितीया स्पर्धा क्रीडिष्यते। इयं स्पर्धा मुम्बई नगरस्य DY पाटिल क्रीडाङ्गणे भारतीय समयानुसारं 7 आरप्स्यते। इतः पूर्वं शुक्रवासरे क्रीडिता प्रथमा स्पर्धा भारतेन विजिता। श्रृङ्खलायाः तृतीयान्तिमा च स्पर्धा मंगलवासरे भविष्यति। इति वार्ताः।